शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। तर्हि इदानीम् अद्य आत्मनिरूपणं ज्ञानाधिकरणमात्मा सद्विविधः जीवात्मा परमात्मा चेति तत्रेश्वरः सर्वज्ञः परमात्मा एक एव जीवस्तु प्रतिशरीरं भिन्नो विभुर्नित्यश्च इति। तर्हि अहं सुखी इत्यादि मनोजन्य प्रत्यक्ष वेद्यः आत्मा। तत्र अहं सुखी इति प्रत्यक्षे तत्र अहम् इति शब्देन कः विषयः भवति इत्युक्तौ आत्मा विषयः भवति। अहं सुखी इति मानसं प्रत्यक्षमिदं भवति। मनसा एव खलु इदं ज्ञातुं शक्यते सुखम् अस्ति इति। सः नित्यज्ञानरूपः इति वेदान्तिनः वदन्ति। नाम वेदान्तिनां मते आत्मनः स्वरूपं किम् इत्युक्तौ सत्यं ज्ञानमनन्तं ब्रह्म इत्याद्युपनिषदि वाक्यैः तैः ज्ञानस्वरूपमेव आत्मा इति वेदान्तिनाम् आशयः भवति। नैयायिकास्तु ज्ञानस्वरूपं न भवति ज्ञानस्य आश्रयः भवति इति अनयोः भेदः विद्यते। नैयायिकास्तु न आत्मा ज्ञानरूपः किन्तु ज्ञानरूपस्य गुणस्य आश्रयः आत्मा इति वदन्ति। यथा गन्धस्य आश्रयः पुष्पं न तु गन्धः एव पुष्पं, यथा वा शुक्लरूपस्य आश्रयः पटः न तु शुक्लरूपमेव पटः, एवं ज्ञानस्य आश्रयः आत्मा न तु ज्ञानमेव आत्मा। तस्मात् ज्ञानाधिकरणत्वम् आत्मनः लक्षणं। ज्ञानम् आत्म ज्ञानाधिकरणत्वम्। अधिकरणत्वं नाम आश्रयः। तर्हि केन सम्बन्धेन ज्ञानम् आत्मनि विद्यते? समवायसम्बन्धेन। यथा गन्धः पृथिव्यां समवायसम्बन्धेन विद्यते एवमेव ज्ञानमपि आत्मनि समवायसम्बन्धेन विद्यते। ज्ञानम् आत्मनि समवायसम्बन्धेन विद्यते। एवं ज्ञानवतु ज्ञानं न केवलं ज्ञानस्यैव अधिकरणं, नाम तत्र अन्येपि नाम आत्मन्येव विद्यमानाः अन्येपि गुणाः सन्ति। ते के इति उच्यते। ज्ञानवत् सुखं दुःखम् इच्छा द्वेषः प्रयत्नः धर्मः अधर्मः संस्कारः। संस्कारः इत्यत्रापि भावनाख्य संस्कारः। भावना इति संस्कारविशेषः। यतः संस्कारः त्रिविधः इति अस्ति। वेगः भावना स्थितिस्थापकः इति त्रिविधः भवति संस्कारः। तेषु त्रिविधेषु संस्कारेषु यः भावनाख्यः भवति संस्कारः सः आत्मनि विद्यते इति। एते गुणाः आत्मनि विद्यन्ते वर्तन्ते। एते सर्वे आत्मनि समवायसम्बन्धेन भवन्ति। तथा च यदि दुःखं वा अनुभूयते सुखं वा अनुभूयते, इच्छा मम इदम् अपेक्षते, द्वेषः कस्यचित् विषये द्वेषः भवति, एवं धर्मः अधर्मः नाम पापं पुण्यं, संस्कारः नाम अयं गुणः स्मृतिं प्रति कारणं भवति। नाम बहवः पदार्थाः अस्माभिः अनुभूयन्ते। नाम अद्य किमपि मया श्रुतम् अथवा दृष्टं तर्हि तद् मया कालान्तरेण तस्य स्मरणं क्रियते, तत् सम्यक् आसीत् इति। तर्हि एदम् अनुभवस्य स्मरणस्य च मध्ये संस्कारः इति गुणः अपेक्षते। अन्यथा अनुभूतस्य पदार्थस्य कथं वा स्मरणं भवेत् इत्यतः तत्र संस्कारः इति गुणः तत्र अपेक्षते। प्रयत्नः नाम प्रवृत्तिः प्रयत्नः इति उच्यते। कर्मणः नाम क्रिया इति उच्यते खलु, एक्शन् इति, तस्य प्राक् प्रयत्नः इति कश्चन गुणः अपेक्षते। एतेषु गुणेषु इदानीं ज्ञान सुख दुःख इच्छाद्वेष प्रयत्न धर्माधर्म संस्कारेषु संस्काराख्येषु गुणेषु सुखं ज्ञानं सुखं दुःखम् इच्छा द्वेषः इति अस्माभिरनुभूयते, अस्माभिर्ज्ञायते इदं सर्वं। किन्तु प्रयत्नः धर्मः अधर्मः संस्कारः इति एते गुणाः सन्ति इत्यत्र अस्माकं तत्र इन्द्रियं प्रमाणं न भवति। नाम इन्द्रियेण अस्माभिः नाम मनोरूपेन्द्रियेण पुण्यमस्ति वा पापमस्ति वा प्रयत्नः अस्ति वा संस्कारः अस्ति वा इति न हि अस्माभिः यथा द्वेषः इच्छा इति तु अस्माभिर्ज्ञायते तद्वत् न ज्ञायते इति अपि अत्र ज्ञातव्यम् अस्ति। अनन्तरं इदानीम् आत्मा इति तथा च एतादृश ज्ञानादि गुणानाम् आश्रयः आत्मा इति जातम्। अयं च आत्मा किं स्वरूपः नाम शरीरमेव वा शरीरापेक्षया अतिरिक्तः वा इति चेत्
अत्र शरीरं तु न आत्मा, शरीरमेव न आत्मा, नाम शरीरम् आत्मा न भवति, किन्तु शरीरादन्यः। यदि शरीरमेव आत्मा तर्हि शरीरमेव आत्मा इति कुतो न भवति इत्यत्र उच्यते। तत्र यदि शरीरमेव आत्मा स्यात् तर्हि शरीरनाशः नाशे सति आत्मापि नश्येत्, आत्मा आत्मनः अपि नाशः भवेत्। यदि भवतु तर्हि आत्मनः नाशः भवतु, तेन कः क्लेशः इति चेत् यदि आत्मनः नाशः स्यात् तर्हि कृतस्य हानम् अकृतस्य अभ्यागमश्च प्रसज्येत। कृतहान अकृताभ्यागम प्रसंगः इति इदमेव उच्यते शास्त्रपरिभाषायां। तर्हि किं कृतस्य कस्य कृतस्य हानं नाम नाशः, अकृतस्य अभ्यागमः नाम प्राप्तिः, किं तत्सर्वम् इति चेत् उच्यते अस्मिन् शरीरे सम्पादितस्य पुण्यस्य शरीरनाशे सति नाशः इति कृतहानं, कस्यचित् पुरुषस्य आबाल्यात् सुखं कस्यचित् दुःखम् इति निष्कारणं पुण्यफलस्य सुखस्य पापफलस्य दुःखस्य च अभ्यागमः अकृताभ्यागमः इति। नाम किमपि नास्ति। अत्र किमुच्यते, आस्तिकदर्शनानुरोधेन जन्म पुनर्जन्म इति, नाम पुनर्जन्म इति किञ्चित् तत्र कश्चन विषयः अङ्गीक्रियते, पापपुण्ययोः अपि अङ्गीकारः अस्ति। तर्हि कश्चित् धनिनां कुले एव कुतः उत्पद्यते, कश्चित् निर्धनः एव उत्पद्यते इति कथं तत्र न, अथवा अन्यथा, अथवा कश्चित् आबाल्यं सः बहु दुःखम् अनुभवति, कश्चित् आबाल्यं सुखम् अनुभवति। सुखं नाम किं, बहु तस्य किं धनं विद्यते, अथवा तस्य बहुविधाः प्रकाराः साहाय्यादिकं बहु विद्यते, कश्चित् तु सर्वदा दुःखमेव अनुभवति इति। इदं तारतम्यं कथं वा अस्ति लोके इति चेत् तत्र दृष्टं किञ्चित् कारणं नैव भवति। नाम कश्चित् धनिनां कुले कश्चित् रामः वा अथवा कृष्णः, कश्चित् एक्स् वै इति स्वीक्रियताम्, कश्चित् तु बहु धनिनां कुटुम्बे उत्पन्नः, सः तस्मिन्नेव कुटुम्बे किमर्थम् उत्पन्नः। अन्यस्तु कश्चित् अत्यन्तं निर्धनकुले अथवा कुटुम्बे उत्पन्नः, किमर्थं सः तत्रैव, तस्य उत्पत्तिस्तत्रैव अभवत्। एवं कश्चित् धनिनां कुले उत्पन्नोपि सः दुःखम् अनुभवति, निर्धनकुले उत्पन्नोपि सुखम् अनुभवति। इदं सर्वं किमपि 2+2=4 इतिवत् तत्र किमपि कार्यकारणभावः अस्माभिः नैव कल्पयितुं शक्यते। तर्हि तत्र किं कारणम् इदम् इति चेत्, तत्र अस्य किं कारणं भवति इति चेत् तत्र शास्त्रे उच्यते पुण्यं पापम् इदं द्वयं तत्र कारणं। नाम यदि कश्चित् सुखम् अनुभवति, धनिनां कुले तत्र जन्म लब्ध्वा सः सुखम् अनुभवति चेत् तस्य पुण्यं तत्र फलम् कारणमिति। यदि तत्र जन्म लब्ध्वापि सः यदि दुःखम् अनुभवति चेत् तत्र पापं कारणम् इति। अन्त्यतो गत्वा सुखस्य कारणं पुण्यं, दुःखस्य कारणं पापम् इति तत्र एवं रीत्या व्यवस्था तत्र क्रियते शास्त्रेण। अतः यदि आत्मा शरीरापेक्षया अन्यः न स्यात् तर्हि किं भवति, कृतस्य पुण्यस्य अथवा प्राप्तस्य आर्जितस्य पुण्यस्य नाशः स्यात्। आर्जित पुण्यस्य नाशे सति किं भवति, यत् समीचीनं कार्यं कृत्वा पुण्यं लब्धं, एकं निमिषम्, तत्र तस्य नाशः स्यात्। एवं यच्च पुण्यम् अथवा पापं न कृतं तस्य प्राप्तिर्वा स्यात् इति। अतः यदि आत्मा इति कश्चित् देहापेक्षया अतिरिक्तः अस्ति चेत् तर्हि मरणं नाम कस्य मरणम् इत्युक्तौ शरीरस्यैव नाशः, तत्र मरणमिति अभिप्रेतः। तर्हि भवद्भिः अस्माभिः कृतस्य पापस्य पुण्यस्य च सञ्चयः कुत्र भवति, कुत्र तस्य आश्रयः, कः तत्र तस्य आश्रयः, आत्मा भवति। तर्हि शरीरस्य नाशोत्तरम् आत्मनः नाशः नास्ति, तत् तथैव तिष्ठति। तर्हि तत्र धर्माधर्मादिकं विद्यते एव। तर्हि तदानुगुण्येनैव पुनः जन्मनः प्राप्तिः, एवं तत्र सुखस्य दुःखस्य वा अनुभवः इत्येवं रीत्या अत्र व्यवस्था कल्पयितुं शक्यते।
इति एवं रीत्या शास्त्रेण प्रतिपाद्यते। तदुत्तरम् आत्मनः किं परिमाणम् इति चेत् सोऽयमात्मा न अणुः, अणुपरिमाणं तु नास्ति। एकं निमिषम्। आत्मनः किं परिमाणम् इति चेत् सोऽयमात्मा न अणुः नापि शरीरपरिमाणवान्। नाम परिमाणस्य स्थूलतया त्रेधा विभागः क्रियते। अणुपरिमाणं, मध्यमपरिमाणं, परममहत्परिमाणम् इति। अणुपरिमाणं नाम अत्यन्तं किम् अल्पं परिमाणं, परममहत्परिमाणं नाम अत्यधिकं परिमाणं, यस्यापेक्षया न्यूनं परिमाणं न विद्यते सः भवति, तद् भवति अणुपरिमाणमिति। यस्यापेक्षया अधिकं परिमाणं न विद्यते तद् भवति परममहत्परिमाणं। मध्ये अनयोः मध्ये विद्यमानं यत् परिमाणं तत् मध्यमपरिमाणम् इति भवति। तथा च अयं नापि आत्मा, सोऽयमात्मा न अणुः नाम परमाणोः यत् यादृशं परिमाणं तादृशपरिमाणम् आत्मनः न सम्भवति। नापि शरीरपरिमाणवान् नाम मध्यमपरिमाणमपि तस्य न विद्यते। किन्तु आकाशवद् विभुः नाम आकाशवत् परममहत्परिमाणं विभुश्च भवति। विभुत्वं नाम किमिति पूर्वं ज्ञातम्। किमर्थम् एवं रीत्या कल्पनीयमिति चेत् उच्यते यद्यणुः स्यात्, यद् आत्मा अणुः भवेत् तर्हि किं भवति, तर्हि गजशरीरस्य अणुभागे वर्तमानस्य तस्य बृहच्छरीरे सर्वत्र सुखादिसंवेदनं न स्यात्। इदानीम् आत्मनि एव खलु सुखं दुःखं च अस्ति। यदि आत्मा अणुपरिमाणं स्यात्, परिमाणं स्यात् नाम आत्मनि अणुपरिमाणमेव भवेत् तर्हि किं भवति, गजशरीरमस्ति, गजस्य बृहत् शरीरं विद्यते, तर्हि तत्र क्वचित् कस्यचित् भागे अणुपरिमाणविशिष्टः आत्मा विद्यते इति अङ्गीकर्तव्यम्। तर्हि तथा स्वीक्रियते चेत् किं भवति इत्युक्तौ सुखं वा दुःखं वा कुत्र भवति, आत्मनि भवति। तर्हि गजशरीरे कदाचित् सर्वत्र शरीरे वेदना अनुभूयते, अस्माभिरपि अनुभूयते। गजशरीरमिति अत्र उपलक्षणम् उदाहरणतया स्वीकृतं। यदा अस्माकमपि ज्वरादिकं भवति तर्हि शरीरे सर्वत्र खलु वेदना अनुभूयते। तर्हि एकत्र अणुपरिमाणश्चेत् एकत्रैव आत्मा भवितुम् अर्हति, शिरसि वा कुत्रचित् हस्ते वा। तर्हि तत्रैव तस्य सुखं वा दुःखं वा तत्र अनुभूयेत, तेन सुखं वा दुःखं वा अनुभूयेत। किन्तु सर्वत्र शरीरे अनुभवः अस्ति, ततः अणुपरिमाणम् आत्मनः इति वक्तुं न शक्यते इति उच्यते। यदि वा गजशरीर परिमितः स्यात् तर्हि भवतु, तद्वारणार्थं शरीरे सर्वत्र एकदैव खलु वेदना अनुभूयते इत्युच्यते, सुखं वा दुःखं वा इति। तर्हि तदर्थं किं क्रियते, शरीरं यावद् विद्यते तावदात्मा इति परिकल्प्यते। तर्हि तत् नाम मध्यमपरिमाणं भवतु, अणुपरिमाणं मास्तु, मध्यमपरिमाणं भवतु इति शङ्का। तर्हि तदा उच्यते यदि वा गजशरीरपरिमितः स्यात् तर्हि तस्यैव आत्मनः गजशरीरनाशे पिपीलिकाशरीरप्राप्तौ तच्छरीरम् अपर्याप्तं स्यात्। तर्हि किं भवति, तर्हि गजशरीरं तु बृहदस्ति इति कृत्वा यावद् गजशरीरं तावत् परिमाणम् आत्मनः इति कल्पितं चेत् तर्हि गजजन्मनः नाशः नाम गजजन्म समाप्तं, नाम गजस्य जन्म समाप्तं, तदुत्तरं स एव आत्मा पिपीलिका जन्म तेनैव आत्मना पिपीलिका जन्म प्राप्तम् इति स्वीक्रियताम्। तर्हि पूर्वं तु गजस्य यावत् शरीरमासीत् तावदस्ति, इदानीं पिपीलिका शरीरं तेन प्राप्तं। तर्हि पिपीलिका शरीरपरिमाणकम् आत्मा इति वक्तुं न शक्यते, पूर्वम् एतदपेक्षया बृहत् खलु आसीत् इति अपर्याप्तं स्यात्। तस्मात् अतः किं क्रियते, एवं मध्यमपरिमाणं यदि अङ्गीक्रियते, यन्मध्यमपरिमाणं तद् अनित्यम् इति काचित् व्याप्तिर्विद्यते। नाम यस्य वस्तुनः मध्यमपरिमाणं भवति तद् वस्तु अवश्यम् अनित्यं स्यात् इति व्याप्तिः गृहीता। यथा वा यत्र यत्र धूमः तत्र अग्निः इति व्याप्तिर्गृहीता, तद्वदेव यत्र यत्र मध्यमपरिमाणं विद्यते तत् सर्वमपि श्रूयते खलु? आं महोदय। तर्हि यद्यत् मध्यमपरिमाणं तत् सर्वमपि अनित्यम् इत्यपि काचित् व्याप्तिर्विद्यते। अतः यदि आत्मनः मध्यमपरिमाणमेव स्यात् तर्हि आत्मा अनित्यः स्यात्। अनित्यश्चेत् तर्हि गजजन्मनः नाशे सति तर्हि आत्मनः अपि नाशः स्यादित्यपि इत्यपि किम् आपत्तिः अत्र विद्यते। अतः आत्मा विभुपरिमाणं परममहत्परिमाणम् अस्ति आत्मनः इति अङ्गीकर्तव्यम्। तस्मात् सर्वेऽपि आत्मानः व्याप्ताः नाम विभवः इति।
रामशरीरे कृष्णोऽस्ति कृष्णशरीरे रामोऽस्ति सर्वेषां शरीरे सर्वेऽप्यात्मानः सन्ति नाम इदानीं तर्हि व्याप्ताः इत्युक्तौ सर्वत्र आत्मा अस्ति इत्युक्तौ तर्हि मम शरीरं यत्र अस्ति तत्र भवतामपि आत्मा अस्ति इति सर्वम् अत्र साङ्कर्यं जातं खलु मया मदीयमेव पापपुण्यस्य फलम् अनुभूयते इत्यत्र किं तत्र नियमम् इति चेत् परन्तु तत् शरीरं यत् कर्मनिमित्तं तस्यैव आत्मनः तस्मिन् शरीरे सुखाद् अनुसन्धानं पूर्वमुक्तं खलु जन्म कारणं किम् इत्युक्तौ शास्त्ररीत्या जन्मनः कारणं भवति पापं पुण्यं च तथा च मदीय आत्मनि विद्यमान पाप पुण्यस्य फलं मदीय शरीरे मया अनुभूयते इत्यतः तत्र कन्फ्यूजन किमपि नास्ति इत्युच्यते नान्यस्य अतः व्याप्ताः आत्मनः तर्हि आत्मनः शरीर विषये परिमाण विषये एतावत्पर्यन्तं निरूपणं जातम्। इदानीम् ईश्वरवादः नाम ईश्वरः इति कश्चित् अस्ति इत्यङ्गीक्रियते। नैयायिकाः जीवशरीरातिरिक्तम् ईश्वरम् अनुमानप्रमाणेन साधयन्ति इति। जीवापेक्षया अतिरिक्तः ईश्वरः इति कश्चित् विद्यते। जीवाश्च असंख्याकाः इत्यपि नानाजीववादिनः ईश्वरवादिनश्च नैयायिकाः भवन्ति। यथा वेदान्तिनां मते तु जीवेश्वरयोः भेदः किमपि नास्ति, तत्र जीवेश्वरयोः वास्तुगत्या अभेदः एव विद्यते। तत्र आत्मापि एकः एव, जीवस्य अतिरिक्तः आत्मा, जीवापेक्ष जीवः इति ईश्वरापेक्ष अतिरिक्तः इति किमपि तत्र नास्ति। अतः अयं भेदः विद्यते। यथा गृहादि निर्माणार्थं पुरुषप्रयत्नः, तर्हि अनुमानेन साधयन्ति ईश्वरः अस्ति इति उक्तं खलु, तत् कथं साधयन्ति इत्युच्यते। यथा गृहादि निर्माणार्थं पुरुषप्रयत्नः आवश्यकः, एवं भूधरादि जगन्निर्माणार्थं, भूः भुवः नाम भूमेः, एवं भूधर शब्दस्य पर्वतादिः अर्थः। अतः भूधरादि जगन्निर्माणार्थं कस्यचित् प्रयत्नः आवश्यकः। तथा च गृहनिर्माणार्थम् अथवा घटस्य निर्माणार्थम् अस्माकं प्रयत्नः अपेक्षते यथा, तद्वदेव जगतः निर्माणार्थं कस्यचित् प्रयत्नः आवश्यकः। तादृशप्रयत्नः कस्य इत्युक्तौ ईश्वरस्य। तादृशयत्नवान् ईश्वरः, स च जीवादन्यः। किमर्थम्? अस्माभिः यथा घटस्य निर्माणं कर्तुं शक्यते तद्वद् जगतः निर्माणं तु कर्तुं न शक्यते इति विपरीतनिश्चयः अस्ति अस्माकम्। अतः एतादृशयत्नवान् ईश्वरः स च जीवादन्यः सर्वज्ञः, तस्य च पुण्यं नास्ति, अतः सुखं नास्ति, पापं च नास्ति इत्यतः दुःखं च न विद्यते। नाम तस्य पुण्यपापे नस्तः, स तु सर्वज्ञः, सर्वं जानाति सः, अतः दुःखं च न विद्यते। तस्मात् विश्वनिर्माणे आवश्यकाः ये ज्ञान इच्छा प्रयत्नाः त्रय एव विशेषगुणाः ते सन्ति तत्र ईश्वरात्मनि। सर्वद्रव्य साधारणाः संख्यादि पंचगुणाश्च तस्मिन् सन्ति। नाम संख्या परिमाण पृथक्त्व संयोग विभागाः, एते पञ्चापि गुणाः सन्ति। आहत्य अष्टगुणः ईश्वरः, नाम अष्टौ गुणाः ईश्वरे सन्ति। तस्य अस्मादिवत् शरीरमपि नास्ति, नाम स्थूल शरीरं किमपि नास्ति इति उच्यते। नवीनास्तु ईश्वरस्य नित्य सुखमस्ति इत्यङ्गीक्रियते। नाम प्राचीनानां मते तु सुखं नास्ति इति आशयः, नवीनानां मते तु नित्य सुखी ईश्वरः इति अस्ति तेषां मते। ईश्वरस्य ज्ञानादि गुणत्रयं नित्यम् एकञ्च, एकमेव तस्य। नाम ज्ञानं नाम नानाज्ञा, अस्माकं यथा वा ज्ञानानां नानात्वं तद्वद् ईश्वरस्य ज्ञानानां नानात्वं नास्ति, एकमेव नित्यं ज्ञानं तस्य अस्ति। तस्य इन्द्रियाभावात् न ज्ञानमुत्पद्यते, अतः तज्ज्ञानं नित्यं। यथा अस्माकम् इन्द्रियाणि विद्यन्ते, तद् यथा इन्द्रियाणि किमाश्रित्य तिष्ठन्ति इति पूर्वं चिन्तितं, स्थूलशरीरमाश्रित्य तिष्ठन्ति। अस्य तु स्थूलशरीरमेव नास्ति इत्युक्तं खलु, अतः इन्द्रियाणामपि अभावः उच्यते। एकमेव तस्य ज्ञानं जगति विद्यमानान् सर्वान् पदार्थान् विषयीकरोति। एवं तस्य इच्छापि एका नित्या च, प्रयत्नश्च नित्यः एकश्च। ईश्वर भिन्नः भवति, एतादृश ईश्वरात् भिन्नः जीवः, स च सुख दुःखादि वैचित्र्यात् शरीरं प्रति भिद्यते। नाम प्रतिशरीरं जीवः भिद्यते। किमर्थं? सुख दुःखादि वैचित्र्यात्। कदाचित् कस्य नाम व्यक्तिभेदेन सुख दुःखानाम् अनुभवः
भिद्यते इत्यतः तस्य सुखादि प्राप्तिः बन्धः देहेन सह सुखदुःखादि गुणनाशः मोक्षः इति जीवस्य विषये नाम सुख बन्धमोक्षौ इत्युच्यते खलु नाम संसारः नाम कः जीवस्य इत्युक्तौ सुखदुःखस्य सुखदुःखयोरनुभवः एव बन्धः अथवा संसारः नाम तर्हि मोक्षः नाम कः इत्युक्तौ आत्यन्तिकी दुःखनिवृत्तिः इति शास्त्रेण उच्यते तर्हि अन्तिम चरम दुःखध्वंसः एव मोक्षः देहेन सह सुखदुःखादि गुणनाशः मोक्षः नाम चरम दुःख नाम यस्य दुःखस्य अनुभवोत्तरं नाशोत्तरं पुनः दुःखं न भवति स तदेव मोक्षः इति नैयायिकानां सिद्धान्तः तदेवं संक्षेपेण निरूपितः आत्मा इति आत्मनः निरूपणं समाप्तम् तर्हि अत्रैव स्थापयामः।